जय श्रीराम। नमाम्याञ्जनीनन्दनं वायुपुत्रं नमामि। प्रभुं वानराणां गणानां सदा रामनामामृतं सेवमानं नमामि। प्रभुं मारुतिं रामदूतं तडित्तेजसं वायुवेगं बलिष्ठं चिरञ्जीविनं दिव्यवज्राङ्गदेहं दितेः सन्ततिं संहारं तं कपीन्द्रं वरेण्यं शरण्यं नितां तं भजेऽहं। महासागरं लीलया लङ्घयित्वा त्वया श्वासिता भूमिकन्या शशोक त्वया राक्षसेन्द्रस्य लङ्का विदग्धा त्वयैहि तादृशी स्वामि सेवा विधत्तता। त्वदीयेन वेगेन तुल्यो न वायर्नवा मानसं मानवानां कपीश सुमित्रासुतप्राणरक्षार्थमेव गिरीन्द्राग्रमुत्पाट्य वेगेन नीतं। वरिष्ठावधान्यास्ति सेवा त्वदीया प्रभुं रामचन्द्रस्त्वयैव प्रसन्नः। त्वमेवासि चादर्शभूतो नराणां भवत्पादपद्मं सदा वन्दनीयम्। त्वमेवाग्रणीद्गीर्वाराणं नराणां त्वमेवासि नेता बलोपासकानां। बुभुःकारनादेन रक्षः समूहास्त्वया नासिता वानरेन्द्रेण सर्वे। दशास्यस्य कीर्तिं विनाशं नयन्तं सुदीनां जनां स्तारयन्तं कपीन्द्रं। प्रभो रामचन्द्रस्य भक्तानवन्तं हनुमन्तमेकं स्मरामि प्रभाते। अहङ्कारयुक्तश्च विद्यामदान्धः सदा द्रव्यलुब्धो हमक्रोधहीनः। महामोहयुक्ते भवेऽस्मिन्निमग्नं हनुमान् हताशं जनं पाहि नित्यम्। इमं संस्तवं रामदूतस्यं रम्यं पठेत् सादरं। यो नरो भक्तियुक्तः समस्तानि दुःखानि नीत्वा विनाशं भवेत्तस्य वातात्मजः सौख्यधाता। इति श्री अपटिकर विरचितः श्रीरामदूतस्तवं सम्पूर्णम्।